श्री गणेश पंचरत्नम भगवत्पाद श्रीमद शंकराचार्य द्वारा भगवान गणेश की स्तुति। मुदाकरात् मोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासलोकरक्षकम् अनायकैकनायकम् विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकं नमामि तं विनायकम् न ते तरातिभीकरम् नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम् समस्तलोकशङ्करम् निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् नमस्करोमि भास्वरम् अकिञ्चिनार्तिमार्जनम् चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नम् आदरेण योऽन्वहम् प्रजल्पति प्रभातकैरुधि स्मरन् गणेश्वरम् अरोगता अदोषतां सुसाहितिं सुपुत्रतां समेहितायुरष्ट्रभूति मधुपैति सोचिरात् मधुपैति सोचिरात् मधुपेति सोचिरात् इति भगवत्पाद श्रीमद् शंकराचार्य कृतं श्री गणेश पंचरत्नम संपूर्णम्। ओम गम गणपते नमः। तस्मै श्री गुरुवे नमः। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि। ओम
गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये